अद्य का क्रीडा भवतु? क्रिकेट्? मास्तु रे, सर्वदा तदेव भवति। तर्हि पादकन्दुकक्रीडा भवतु वा? परन्तु कन्दुकः नास्ति खलु? आम्, कन्दुकं विना सा क्रीडा न भवति। तर्हि अद्य वयं न क्रीडामः किम्? चिन्ता मास्तु, तत्र पश्यतु, अग्रजा पूर्वी आगच्छति। अयि भोः, अद्य न क्रीडन्ति किम्? क्रीडितुम् इच्छामः, परन्तु का क्रीडा इति न जानीमः। चिन्ता मास्तु, अहं क्रीडयामि। उत्तमं भोः, धन्यवादः। क्रीडा का? क्रीडायाः नाम अस्ति अहमस्मि शिवाजी। कथं क्रीडाम? वदामि, सावधानं शृण्वन्तु। अस्यां क्रीडायां भवत्सु अन्यतमः शिवाजी नामकः धावकः भवतु। अपरः एकः अनुधावकः भवतु। अन्ये सर्वे सामान्यधावकाः भवन्तु। शिवराजस्य ग्रहणमेव अनुधावकस्य उद्देशः। शिवराजस्य रक्षणमेव सर्वेषां सामान्यधावकानां लक्ष्यम्। तन्निमित्तं ते उचिते समये एकैकशः स्वयं शिवराजाः भवेयुः। प्रथमं क्रीडाक्षेत्रस्य परिमितिं दर्शयामि। प्रतिपार्श्वं 30 मीटर् मितं दैर्घ्यम्। इतः 30 मीटर्। मम वामतः अपि तथैव। सीमां कोऽपि धावकः अतिक्रमति चेत् सः बहिर्गतः भवति। अग्रे किम्? भवान् अनुधावकः भवतु। भवान् शिवराजः भवतु। यदा अहं कुरु इति वदामि तदा अनुधावकः शिवराजं प्रतिधावति। अनुधावकः ग्रहीतुं यथा न शक्नुयात् तथा शिवराजः इतस्ततः शीघ्रं धावति। तदा वयं किं कुर्मः? भवन्तः सर्वे सामान्यधावकाः भूत्वा इतस्ततः, परन्तु शिवराजस्य समीपे एव धावन्तु। अनन्तरं भवन्तः शिवराजस्य रक्षणं कुर्युः। कथम्? तत् सुलभम्। भवत्सु कोऽपि अहमस्मि शिवाजी इति उच्चैः उद्घोषयन् अनुधावक शिवराजयोः मध्ये धावतु। तथा कृतवान् क्रीडकः स्वयं शिवराजः भवति। अनुधावकः पूर्वतनं धावकं त्यक्त्वा नूतनं शिवराजं ग्रहीतुं प्रयतते। तत् पूर्वमेव अनुधावकः शिवराजं गृह्णाति चेत्? अनुधावकः यदा शिवराजं गृह्णाति तदा क्रीडायाः आवृत्तिः समाप्तिं याति। तर्हि क्रीडा एकवारमेव भवति किम्? न, नूतनं जनद्वयम् अनुधावकपदे शिवराजपदे च नियोज्य क्रीडाम् अनुवर्तयाम। एवं नैकवारम् अहमस्मि शिवाजी क्रीडायाः अनुवर्तनं भवितुमर्हति। तर्हि किमर्थं विलम्बः? क्रीडाम। आम्, क्रीडामः। सर्वे सिद्धाः खलु? अनुधावकः सिद्धः, शिवराजः अपि सिद्धः वा? आम्, वयं सर्वे सिद्धाः। कुरु। कोऽपि मां रक्षतु। अहमस्मि शिवाजी। भवती तं रक्षितवती वा? पश्यतु, भवतीं शीघ्रं गृह्णामि। शिवराजः गृहीतः। अन्यजनद्वयम् अनुधावकपदे शिवराजपदे च नियोजयाम। क्रीडाम् अनुवर्तयाम च। जय भवानी। वीर शिवाजी। जय भवानी। वीर शिवाजी। जय भवानी। वीर शिवाजी। नमस्ते। भारते अन्यत्र च को वा शिवाजी महाराजं न जानाति? सार्धशतकत्रयात् पूर्वं यदा मोगलादयः आक्रमकाः भारते सर्वत्र स्वशासनं प्रसारयन्ति स्म तदा शिवाजी महाराजः हिन्दुसाम्राज्यं स्थापितवान्। अनेन सः भारतीयेषु क्षात्रतेजः पुनर्जागरितवान्, नवोत्साहं पूरितवान् च।
धर्मयुक्तं शासनं कृतवान्। छत्रपतिः शिवाजीराजः युद्धे राज्यव्यवहारे योग्यानां नियोक्तौ च निपुणः आसीत्। मात्रा गुरुणा आप्तैश्च प्रेरितः शिवराजः अधुनापि सर्वेषां भारतमूलानां प्रेरकशक्तिः अस्ति, यां च उद्योतयति इयं क्रीडा। अस्यां क्रीडायाम् अहमस्मि शिवाजी इति घोषयन्तः बालाः शिवराजं साकारीकुर्वन्ति। शिवराजः इव शक्तिशालिनः योग्याः च भवितुं प्रेरणां प्राप्नुवन्ति। जयतु संस्कृतं विश्वपोषकं। जय भवानी वीर शिवाजी।